नमो नमः। तंत्रयुक्ति प्राचीना भारतीय शोधाभिव्यक्ति पद्धति। तृतीये अस्मिन् व्याख्याने वयं द्वितीय प्रविभागं प्रविशामः। द्वितीय प्रविभागः तंत्रयुक्तीनां परिचयः इति। प्रथमे तावत् विभागे उपनिषदः वेदाः कथं सत्यान्वेषणनिष्ठां प्रेरयन्ति इति दृष्टवन्तः। कथं तेन अज्ञानविस्फोटनमेव जातं, कथं महती प्राचीनभारतीयग्रन्थसम्पत् समुद्भूता इति दृष्टवन्तः। तदग्रे च इयं महती ज्ञानसम्पत् व्यवस्थितविचारप्रतिपादनपद्धतिभिः विविधशास्त्रगताभिः अग्रिमसन्ततिं प्रति इयं सम्पत् आनीता। परन्तु इमाः पद्धतयः व्यवस्थितविचारप्रतिपादनपद्धतयः नानाशास्त्रेषु विकीर्णाः इति वयं दृष्टवन्तः। योगशास्त्रे, न्यायशास्त्रे, मीमांसाशास्त्रे इत्येवम् एकत्र तेषां सङ्कलनं वर्तते वा इति प्रश्नः कृतः। तन्त्रयुक्तयः एव तदेकं स्थानं यत्र व्यवस्थितविचारप्रतिपादनपद्धतयः एकत्रीकृताः इति, क्रोडीकृताः इति। अधुना तासां तन्त्रयुक्तीनां परिचयं प्राप्नुमः। अस्मिन्नपि प्रविभागे चत्वारः अंशाः भवन्ति। तन्त्रयुक्तीनां परिभाषाः, व्युत्पत्तयः, परिचयः, अग्रे च उपयोगस्य इतिहासः। तन्त्रयुक्तयः न केवलं सिद्धान्तरूपेण आसन्, तेषां प्रयोगः अपि आसीत्। प्रयोगस्य इतिहासः तमिळ्भाषायां, संस्कृतभाषायां, पालीभाषायाम् इत्येवं भारतस्य प्राचीनभाषासु, प्राचीनसाहित्येषु बहुत्र तन्त्रयुक्तीनां प्रयोगः आसीत्। तन्त्रयुक्तीनाम् अवयवाः के? तन्त्रगुणाः, तन्त्रदोषाः, तन्त्रयुक्तयः इति। अन्ते च शास्त्रेषु विवेचितानि तन्त्रयुक्तीनां प्रयोजनानि, कार्याणि इति। एतान् अंशान् तन्त्रयुक्तिपरिचयरूपेण वयं पश्यामः। अधुना तन्त्रयुक्तीनां परिभाषाः। ततः पूर्वं डॉक्टर् लेले इति महोदयः 81तमे वर्षे सः विशिष्टरूपेण तन्त्रयुक्तीनां पृष्ठभूमिम् आरचयति, येन वयं तन्त्रयुक्तेः समीचीनं परिचयं प्राप्तुं शक्नुमः। लेले महोदयस्य वाक्यानि प्रश्नरूपेण सन्ति, येषाम् उत्तरं तन्त्रयुक्तिः इति। ते प्रश्नाः विशिष्टाः, येषाम् एकमेव उत्तरं तन्त्रयुक्तिः इति। ते प्रश्नाः इत्थं भवन्ति। किं प्राचीनभारतीयैः वैज्ञानिकग्रन्थरचनायाः काचित् रूपरेखा परिकल्पिता आसीत्? किं ते वैज्ञानिकविषयस्य सुव्यवस्थितप्रतिपादनपद्धतिं विकसितां कृतवन्तः? किं ते निर्दिष्टविषयस्य सर्वान् पक्षान् विवेचितवन्तः, उत केवलेषु केषुचिदेव पक्षेषु चर्चां परिसीमितां कृतवन्तः? किं ते भूतपूर्वाणां समकालिकानां च चिन्तकानां मतानि उद्धृतवन्तः? तेषां परस्परसन्दर्भनिर्देशस्य का पद्धतिः आसीत्? नवविचारसिद्धान्तप्रतिष्ठापनाय ते कस्य शैलीविशेषस्य उपयोगमकारुषुः? विषयस्य सुबोध्यत्वं, सम्यक् वेद्यत्वं, रसनीयतां च साधयितुं किं प्रयत्नः कोऽपि आसीत् तेषां? किं प्राचीनभारतीयबुद्धिजीविभिः वैज्ञानिकग्रन्थलेखनस्य काचित् पद्धतिः विनिर्मिता आसीत्?
इति प्रश्नानां सरणिरेव कृता लेले महोदयेन। तस्य उत्तररूपेण तन्त्रयुक्तिः इति उत्तरम्। एवञ्च तन्त्रयुक्तिः वैज्ञानिकग्रन्थरचनायाः रूपरेखा, सुव्यवस्थितप्रतिपादनपद्धतिः, निर्दिष्टविषयस्य सर्वपक्षविवेचनस्य उपकरणं, भूतपूर्वाणां समकालिकानां च चिन्तकानां मतोद्धरणाय सहकारी, परस्परसन्दर्भनिर्देशनस्य तत्र सहकारिणी इयं पद्धतिः, नूतनशैलीविशेषस्य आविष्करणाय सहकरोति तन्त्रयुक्तिः, विषयस्य सुवेद्यत्वं रसनीयताञ्च वर्धयति तन्त्रयुक्तिः, वैज्ञानिकग्रन्थलेखनस्य इयं पद्धतिः इति। एवम् एतेषां सर्वेषां प्रश्नानां द्वारा तन्त्रयुक्तीनां वैशिष्ट्यम् अस्माभिः ज्ञातुं शक्यते, कुत्र तेषां योगदानम् इति अस्माभिः ज्ञातुं शक्यते। लेले महोदयः यथा तन्त्रयुक्तीनां विषये स्वविचारं प्रकटयति, एवं 20th शताब्दस्य 20th सेञ्चुरी इति उच्यते, तस्य आरम्भकालादपि अनेके अर्वाचीनाः विद्वांसः तन्त्रयुक्तीनां विषये जानन्ति स्म, परन्तु दौर्भाग्यं ते जानन्ति स्म चेदपि तस्य प्रयोगः न आगतः इति। एवं तन्त्रयुक्तीनां विषये ये विद्वांसः ज्ञातवन्तः पूर्वमेव स्वशोधकार्ये तस्य उल्लेखञ्च कृतवन्तः, तेषां दृष्ट्या का नाम तन्त्रयुक्तिः इति किञ्चित् अत्र सङ्कलितान् विचारान् शृणुमः। श्यामाशास्त्री इत्ययं महोदयः, यः कौटिल्यार्थशास्त्रस्य इदं प्रथमतया आङ्ग्लानुवादं कृतवान्, सः महोदयः कथयति, ग्रन्थस्य योजना, ग्रन्थस्य स्वरूपं तन्त्रयुक्तिः इति, प्लान् आफ् अ ट्रिटैस्। सतीश्चन्द्रविद्याभूषणः इत्ययं विद्वान् कथयति, वैज्ञानिकतर्काणां रूपं, फार्म्स् आफ् सैण्टिफिक् आर्ग्युमेण्ट् तन्त्रयुक्तिः, तानि औपचारिकाणि तत्त्वानि यानि वैज्ञानिकस्य कार्यस्य वास्तविकं रूपम् आपादयन्ति इति। गरहाड ओबरहैमर, फार्मल एलिमेंट्स विच गेव फॉर्म टू अ साइंटिफिक वर्क इति तंत्रयुक्तिः परिचाययति। एन्.ई. मुत्तुस्वामी इत्ययं महोदयः, यः तंत्रयुक्तिविचारः इति ग्रन्थस्य प्रकाशने महत् कार्यं कृतवान्, तस्य दृष्ट्या सा सदुपायान्विता कार्यप्रणाली, या वैज्ञानिकग्रन्थानां व्यवस्थितरूपेण रचनार्थं विशदीकरणार्थं च दक्षतां प्रयच्छति, सा तन्त्रयुक्तिः। Methodology and technique which enable one to compose and interpret scientific treatises correctly and intelligently इति कथयति। किञ्च अग्रे काले आगते सति एस्थर् सालमन् इति इयं संस्कृतज्ञा कथयति, विषयप्रतिपादनपद्धतिः तथा च शास्त्रविषयव्याख्यानन्यायाः तन्त्रयुक्तयः इति। मेथड ऑफ ट्रीटमेंट, मैक्सिम्स फॉर द इंटरप्रिटेशन ऑफ टेक्स्चुअल टॉपिक्स इति तस्याः मतं, तस्याः परिचयवचनं तन्त्रयुक्तीनां विषये। संस्कृतभाषायां सैद्धान्तिकवैज्ञानिकशास्त्राणां ग्रन्थरचना पद्धतिः इति वामनकेशवलेले महोदयः कथयति, मेथडालजी ऑफ थियोरेटिको साइंटिफिक ट्रिटाइसेस इन संस्कृतम् इति। सतीश्चंद्र मित्तल इत्ययं विद्वान्, यः कौटिल्य अर्थशास्त्र विषये कृतपरिश्रमः, सः कथयति, विज्ञानग्रन्थरचने उपायः, एन एक्सपीडियंट इन राइटिंग ऑफ द साइंस इति। 2000तमे वर्षे तस्य मतमिदं तन्त्रयुक्तीनां विषये। के.वी. शर्मा इत्ययं महाभागः कथयति, विज्ञानविषयक संस्कृतग्रन्थानां पद्धतिः, मेथडालजी इन संस्कृत टेक्स्ट ऑन साइंस इति। एवञ्च 1909 तः आरभ्य
2006 षडधिक-द्विसहस्रतमवर्षपर्यन्तं विदुषाम् अवधाने तन्त्रयुक्तिः आसीदेव. सर्वेषामपि मतं सामान्यतः समानमेव. वैज्ञानिकग्रन्थरचनपद्धतिः तन्त्रयुक्तिः इति एतेषां विदुषां मुखादपि वयं तन्त्रयुक्तेः परिचयं ग्रहीतुं शक्नुमः. किञ्चित् शास्त्रीयशैल्या तन्त्रयुक्तीनां व्युत्पत्तिं पश्यामः चेत् तन्त्रस्य युक्तयः इति. तर्हि तन्त्रम् इति शब्दस्य कः अर्थः इति चेत् तत्र आयुर्वेदः, शाखा, विद्या, सूत्रं, ज्ञानं, शास्त्रं, लक्षणं, तन्त्रम् इत्यनर्थान्तरम् इति आयुर्वेदः इत्यादयः अर्थाः तन्त्रशब्दस्य वर्तन्ते. परन्तु अस्मिन् प्रसङ्गे तन्त्रयुक्ति इति यत् समस्तपदं, तन्त्रयुक्तिः इति यत् समस्तपदं तदन्तर्गतं यत् तन्त्रपदं तस्य शास्त्रम् इत्ययम् अर्थः स्वीकर्तुं योग्यः, सुसङ्गतः भवति. शास्त्रं तन्त्रयुक्तिः. तत्र तन्त्रयुक्तिः इत्यस्य तन्त्रम् इत्यस्य कथं शास्त्रम् इत्यर्थः इति चेत् तन्त्रशब्दस्यैव तन्त्रशास्त्रम् इति यदस्ति, शक्त्युपासकानाम् इदं यत् तन्त्रशास्त्रमस्ति तत्र एकं विशिष्टं तत्र विवरणं तैः दत्तमस्ति. तत् शास्त्रम् इत्यस्मिन् अर्थेपि तत्र सम्यक् समन्वेति. तनोति विपुलान् अर्थान् तत्त्वमन्त्रसमन्वितान् त्राणञ्च कुरुते यस्मात् तन्त्रम् इत्यभिधीयते इति. वस्तुतः अजितागमतन्त्रावतारपटले इदं निर्वचनं तन्त्रशब्दस्य शास्त्रकारैः कृतमस्ति. तन्त्रशास्त्रं यदस्ति, शक्त्युपासनं, तत्सन्दर्भे तन्त्रशब्दस्य अयमर्थः उक्तः. परन्तु तस्य अर्थः विस्तारयितुमपि शक्यः. न केवलं तन्त्रशास्त्रं तन्त्रपदवाच्यं, तन्त्रम् इत्येतत् शास्त्रसामान्यबोधकं पदम् इत्यपि स्वीकर्तुं शक्यते. तत्र अयं श्लोकः तस्य समन्वयः कर्तुं शक्यः. विपुलान् अर्थान् तनोति. यत् तनोति तत् तन्त्रं. किं तनोति? विपुलान् अर्थान्. तत्र नैके विषयाः यस्मिन् भवन्ति तत् तन्त्रम् इत्युच्यते. इदानीं योगः इति एतत् तन्त्रं वा इति चेत् सत्यं. तत्र नैके विषयाः, विपुलाः अर्थाः तत्र भवन्ति. शरीरस्वास्थ्यं, मनस्वास्थ्यं, प्राणायामः, धारणा, ध्यानं, समाधिः, क्लेशाः इत्येवं नैके विषयाः तत्र प्रतिपादिताः. अतः यस्मिन् नैके विपुलाः अर्थाः सन्ति तत् तन्त्रं तनोति इति तन्त्रं. किञ्च तत्त्वमन्त्रसमन्वितं. तत्त्वं नाम सिद्धान्तः, मन्त्रः, मन्त्रो नाम तस्य अर्थः द्विविधः भवितुमर्हति. मन्त्रशब्दस्य मत्रिगुप्तभाषणे इति धातोः व्युत्पन्नस्य यत्र तत्र मनुष्याणां कृते हितवचनमस्ति. यथा कश्चन मन्त्री राज्ञः हितं मन्त्रयते, एवमेव यस्मिन् मनुष्याणां हितं बोधितमस्ति तत् मन्त्रशब्दवाच्यं भवितुमर्हति. तत्त्वं सत्यं यदस्ति तदपि तन्त्रं. सो तर्हि विपुलार्थवत् तन्त्रं, यस्मिन् तत्त्वानि कथितानि मन्त्राश्च विद्यन्ते तत् तन्त्रं. किञ्च येषां विचाराणां मननेन वयं रक्षिताः भवामः तदपि मन्त्रशब्दवाच्यं भवति. तस्मात् तादृशविचारसमन्वितमपि तन्त्रं भवितुमर्हति. त्राणञ्च कुरुते यस्मात्, यच्च मनुष्यान् हितमार्गप्रवर्तनेन रक्षति तत् तन्त्रम् इत्यभिधीयते. तर्हि विपुलार्थवत् तन्त्रं, तत्त्ववत् तन्त्रं,
ಮಂತ್ರವತ್ ತಂತ್ರಂ ತ್ರಾಣಕರ್ತೃತಂತ್ರಂ ತರ್ಹಿ ಶಾಸ್ತ್ರಮಪಿ ಇದಂ ಸರ್ವಂ ಕರೋತಿ ಇತಿ ಕೃತ್ವಾ ಶಾಸ್ತ್ರಂ ಅಪಿ ತಂತ್ರಪದವಾಚ್ಯಂ ಭವಿತುಮರ್ಹತಿ ಅಸ್ಮಿನ್ ಸಂದರ್ಭೆ. ತಸ್ಮಾತ್ ತಂತ್ರಯುಕ್ತಿ ಇತ್ಯಸ್ಮಿನ್ ಸಂದರ್ಭೆ ಯದಿದಂ ಶಾಸ್ತ್ರಂ ವಿಪುಲಾರ್ಥಾದಿ ಅರ್ಥ ಸಮನ್ವಿತಂ ತತ್ ಶಾಸ್ತ್ರಂ ತತ್ರ ತಂತ್ರಯುಕ್ತಿ ಘಟಕೀಭೂತ ತಂತ್ರಪದಾರ್ಥಃ ಇತಿ ಸ್ವೀಕರ್ತುಂ ಶಕ್ಯತೆ. ತರ್ಹಿ ತಸ್ಮಿನ್ ಸಮಸ್ತಪದೇ ಯುಕ್ತಿಃ ಇತ್ಯಪಿ ಪದಮಸ್ತಿ. ಯುಕ್ತಿಶಬ್ದಸ್ಯ ಕಃ ಅರ್ಥಃ ಇತಿ ಚೇತ್ ಯುಜ್ಯಂತೆ ಸಂಕಲ್ಪ್ಯಂತೆ ಸಂಬಧ್ಯಂತೆ ಪರಸ್ಪರಂ ಅರ್ಥಾಃ ಸಮ್ಯಕ್ತಯಾ ಪ್ರಾಕರಣಿಕೆ ಅಭಿಮತೆ ಅರ್ಥೆ ವಿರೋಧ ವ್ಯಾಘಾತಾದಿ ದೋಷಜಾತಂ ಅಪಾಸ್ಯ ಅನಯಾ ಇತಿ ಯಯಾ ಪದ್ಧತ್ಯಾ ಅರ್ಥಾಃ ಸಂಬಧ್ಯಂತೆ ವಿಪುಲಾಃ ಅರ್ಥಾಃ ಉಕ್ತಾಃ. ತಂತ್ರಶಬ್ದಸ್ಯ ಅರ್ಥಕಥನ ಸಮಯೇ ತಂತ್ರಂ ನಾಮ ಯತ್ರ ವಿಪುಲಾಃ ಅರ್ಥಾಃ ಭವಂತಿ ಪರಸ್ಪರಂ ಸಂಬದ್ಧಾಃ ವಾ ಅಸಂಬದ್ಧಾಃ ವಾ ಇತಿ ನೋಕ್ತಂ. ತರ್ಹಿ ಪರಸ್ಪರಂ ಸಂಬದ್ಧಾಃ ಏವ ಅರ್ಥಾಃ ಸಂಬಂಧನಂ ಯುಕ್ತೀನಾಂ ಕಾರ್ಯಂ. ನೈಕೆ ವಿಚಾರಾः ಭವಂತಿ. ಆಸನಮಸ್ತಿ, ಪ್ರಾಣಾಯಾಮः अस्ति, ಪ್ರತ್ಯಾಹಾರः अस्ति, ಧಾರಣಾ अस्ति. ಯೋಗಶಾಸ್ತ್ರೆ ಸರ್ವೇಷಾಂ ವ್ಯವಸ್ಥಾಪನಮಸ್ತಿ ಖಲು. ಯಮಃ ಪ್ರಥಮಂ, ಅನಂತರಂ ನಿಯಮಃ, ಅನಂತರಂ ಆಸನಂ ಇತಿ ವಿಚಾರಾಣಾಂ ಸಂಯೋಜನಂ ಯದಸ್ತಿ ತತ್ ತದರ್ಥಂ ಯಾದೃಶಂ ಚಿಂತನಂ ಸಹಕರೋತಿ, ಯಾದೃಶ ಉಪಾಯಾಃ ಸಹಕುರ್ವಂತಿ ತೇ ಉಪಾಯಾಃ ಯುಕ್ತಿಪದವಾಚ್ಯಾಃ ಭವಂತಿ. ಅನೇನ ವ್ಯವಸ್ಥಿತ ವಿಚಾರ ಸಂಯೋಜನೇನ ತತ್ರ ವಿರೋಧಃ ವಾ ವದತೋ ವ್ಯಾಘಾತೋ ವಾ ಯಥಾ ನ ಭವೇತ್ ತಥಾ ಯಾನಿ ಉಪಕರಣಾನಿ ಸಹಕುರ್ವಂತಿ ವಿಚಾರಾಣಾಂ ಸುಸ್ಥಿತ ವ್ಯವಸ್ಥಿತ ಸಂಯೋಜನಾಯ ತಾಃ ಯುಕ್ತಯಃ ಇತಿ. ನ್ಯಾಯಶಾಸ್ತ್ರೇಪಿ ಯುಕ್ತೀನಾಂ ನಿರ್ವಚನಂ ಕ್ರಿಯತೆ. ಇತರೇತರಾಭಿಸಂಬದ್ಧಸ್ಯ ಅರ್ಥಸಮೂಹಸ್ಯ ಉಪದೇಶಃ ಪರಸ್ಪರಂ ಸಂಗತಾನಾಂ ಅಭಿಸಂಬದ್ಧಾನಾಂ ವಿಚಾರಾಣಾಂ ಉಪದೇಶಾಯ ಯೇ ಉಪಾಯಾಃ ಸಹಕುರ್ವಂತಿ ತೇ ಉಪಾಯಾಃ ಯುಕ್ತಿಪದವಾಚ್ಯಾಃ ಭವಂತಿ. ಏವಂಚ ತಂತ್ರಸ್ಯ ಯುಕ್ತಯಃ ವಿಪುಲಾರ್ಥ ವಿಚಾರಾಣಾಂ ವಿಪುಲಾರ್ಥವತಾಂ ಶಾಸ್ತ್ರಗತ ವಿಚಾರಾಣಾಂ ತತ್ರ ವ್ಯವಸ್ಥಿತರೂಪೇಣ ಪ್ರತಿಪಾದನಾಯ ಸಹಕಾರಿಣ್ಯಃ ಯಾಃ ತಾಃ ಯುಕ್ತಯಃ. ತರ್ಹಿ ತಂತ್ರಯುಕ್ತಿಪದೇನ ಶಾಸ್ತ್ರರಚನ ಪದ್ಧತಿಃ ಇತ್ಯೇವ ಅರ್ಥಃ ಅಸ್ಮಾಭಿಃ ಪರ್ಯವಸಾತುಂ ಶಕ್ಯಃ. ಅಯಂ ವ್ಯುತ್ಪತ್ತಿಗಮ್ಯಃ ಅರ್ಥಃ ಭವತಿ. ಕೇಚನ ವಿದ್ವಾಂಸಃ ಯೇ ತಂತ್ರಯುಕ್ತೀನಾಂ ಉದ್ಭವಸ್ಯ ವಿಷಯೇ ಚಿಂತಿತವಂತಃ ತೇಷಾಂ ಮತಂ ಅಸ್ತಿ ಯತ್ ಕೌಟಿಲ್ಯ ಅರ್ಥಶಾಸ್ತ್ರೇ ಸಾಕ್ಷಾದುಕ್ತತ್ವಾತ್ ತಂತ್ರಯುಕ್ತೀನಾಂ ಪ್ರಾಯಃ ತತಃ ಪೂರ್ವಂ ತೇಷಾಂ ಉದ್ಭವಃ ಜಾತಃ ಸ್ಯಾದಿತಿ ಕೇಷಾಂಚನ ವಿದುಷಾಂ ಮತಂ ವಿದ್ಯಾಭೂಷಣಾದೀನಾಂ. ಕಿಂಚ ಅನ್ಯೇಪಿ ಕೇಚನ ವಿದ್ವಾಂಸಃ ಕಥಯಂತಿ ಅಷ್ಟಾಧ್ಯಾಯ್ಯಾಂ ಪಾಣಿನೀಯ ಅಷ್ಟಾಧ್ಯಾಯ್ಯಾಂ ತಂತ್ರಯುಕ್ತೀನಾಂ ಸೂಚನಾಃ ವರ್ತಂತೆ. 12-13 ಯುಕ್ತೀನಾಂ ಉಪಲಬ್ಧಿಃ ಅಸ್ತಿ. ಪ್ರಾಯಃ ಪಾಣಿನೇಃ ಉತ್ತರಕಾಲಿಕಃ ಕಶ್ಚನ ಪಾಣಿನಿನಾ ಪ್ರೇರಿತಃ ಸನ್ ತತಃ ತಂತ್ರಯುಕ್ತೀನಾಂ ನಿರ್ಮಾಣಂ ಕೃತವಾನ್ ಸ್ಯಾತ್. ತಸ್ಮಾತ್ ತದುತ್ತರಕಾಲಿಕಃ ತಂತ್ರಯುಕ್ತೀನಾಂ ಉದ್ಭವಃ ಇತ್ಯಪಿ. ಕೌಟಿಲ್ಯಾರ್ಥಶಾಸ್ತ್ರಾತ್ ಪೂರ್ವಮಿತಿ ಕೇಚನ, ಪಾಣಿನೇಃ ಪರಮಿತಿ ಕೇಚನ ಲೆಲೆ ಇತ್ಯಾದಿ ಮಹೋದಯಾಃ. ತಸ್ಮಾದ್ ಏವಂ ಪ್ರಾಯಃ 6ಠ ಶತಮಾನಂ ಅಥವಾ 5ಮ ಶತಮಾನಂ ಸಾಮಾನ್ಯಯುಗಾತ್ ಸಾಧಾರಣಯುಗಾತ್ ಪೂರ್ವಕಾಲೆ 6ಠ ಶತಮಾನೆ ವಾ 5ಮ ಶತಮಾನೆ ವಾ ತಂತ್ರಯುಕ್ತೀನಾಂ ಉದ್ಭವಃ ಜಾತಃ ಸ್ಯಾತ್ ಇತಿ ಸಾಮಾನ್ಯತಃ ವಿದುಷಾಂ ವಿಚಾರಃ ವರ್ತತೆ. ಯದಿ ಕೇಚನ ತಂತ್ರಯುಕ್ತೀನಾಂ ಉದ್ಭವ ವಿಷಯೇ ಅಪಿ ಉತ್ಸುಕಾಃ ಭವಂತಿ ತೇಷಾಂ ಸಮಾಧಾನಾಯ.
किंच इमास्तंत्रयुक्तयः प्रयुक्ताः इति अवधानार्हः विषयः। समीचीनं भवनं निर्मितं भवति, किन्तु तत्र कोऽपि न निवसति चेत् तत् पुनः भूतपिशाचग्रस्तं भवति। एवं कथा नास्ति तंत्रयुक्तीनां। समीचीना व्यवस्था कल्पिता, समीचीनव्यवस्थायाः उपयोगः अपि कृतः। शास्त्ररचनपद्धतीनां तंत्रयुक्त्याख्यानां निर्माणमपि कृतं, तेषां विपुलः प्रयोगः अपि उपलभ्यते। अनेन वयं ज्ञातुं शक्नुमः यत् इट् इस् अ रोबस्ट मेथडालजी विच हैज़ बीन यूज्ड बाय पीपल। नाम तत् समीचीनं, येन बहवः उपयुक्तवन्तः, बहवः शास्त्रकाराः तां पद्धतिम् उपयुक्तवन्तः। तस्य प्रयोगेतिहासस्य ज्ञानेन किं जायते इति चेत्, ओ एतैः सर्वैः उपयुक्तं, तर्हि अस्माभिरपि तद् उपादेयम् इति तंत्रयुक्तीनां प्रयोगस्य इतिहासः तंत्रयुक्तीनाम् उपादेयतां वर्धयति। तदर्थम् एतद् अपि अवश्यं किञ्चित् अस्माभिः ज्ञातव्यम्। इदं विशिष्टम् अस्ति यत् तंत्रयुक्तयः राजनीतिशास्त्रे प्रयुक्ताः, कौटिल्य अर्थशास्त्रे, दर्शनशास्त्रे अपि तंत्रयुक्तीनां प्रयोगोपलब्धिः अस्ति। न्यायसूत्रभाष्ये, युक्तिदीपिका इति सांख्यकारिका व्याख्याने, शाङ्करब्रह्मसूत्रभाष्येपि तंत्रयुक्तीनां छाया अस्ति। आयुर्वेदे तावत् बृहत्त्रयीकाराः सर्वेपि तंत्रयुक्तीनाम् उपयोगं कृतवन्तः। चरकसंहिता, सुश्रुतसंहिता, अष्टाङ्गसंग्रहः इत्येवम् आयुर्वेदशास्त्रेपि तंत्रयुक्तीनां प्रयोगः अस्ति। किंच विष्णुधर्मोत्तरपुराणम् इति यत् पुराणमस्ति, तत्र ललितकला, चित्रकला, शिल्पकला सम्बद्धाः विचाराः सन्ति। तत्सन्दर्भे तंत्रयुक्तीनां प्रयोगः अस्माभिः उपलक्षयितुं शक्यते। किंच केचन स्वतन्त्राः अपि ग्रन्थाः तंत्रयुक्तीनां विषये वर्तन्ते। तंत्रयुक्तिविचारः इति नवमशतमाने नीलमेघभिषजा रचितः ग्रन्थः अस्ति। तंत्रयुक्तिः इत्यपि कश्चन स्वतन्त्रः ग्रन्थः अस्ति, यस्य कर्ता वा कालः वा न ज्ञायते। किंच शक्त्युपासनपरं तंत्रशास्त्रं यदस्ति, तत्रापि तंत्रयुक्तीनाम् उपलब्धिः अस्ति। ईश्वरप्रत्यभिज्ञा विवृतिविमर्शिनी, स्वच्छन्दतन्त्रं, वामकेश्वरीमतविवरणम् इत्येतेष्वपि ग्रन्थेषु तंत्रयुक्तयः दृश्यन्ते। एवञ्च कौटिल्य अर्थशास्त्रस्य कालः सामान्ययुगात् साधारणयुगात् पूर्वं पञ्चमशतमानं। तत्र तंत्रशास्त्रस्य ग्रन्थाः ये सन्ति, ईश्वरप्रत्यभिज्ञा विवृतिविमर्शिनी इत्यादि, तत्र अर्वाचीनतमं शास्त्रं वामकेश्वरीमतविवरणमिति, तत् तु सामान्ययुगस्य द्वादशशतमानस्य ग्रन्थः सः। अस्मात् सप्तशताधिकसहस्रवर्षाणां प्रयोग इतिहासः वर्तते तंत्रयुक्तीनाम् इत्येतद् अवधानार्हं। नानाशास्त्रेषु इत्यपि अवधानार्हं तंत्रयुक्तीनां प्रयोगस्य इति। राजनीतिशास्त्रादारभ्य दर्शनशास्त्रमन्तर्भाव्य, आयुर्वेदशास्त्रमन्तर्भाव्य, पुराणशास्त्रे अपि, पुराणे अपि, पुराणग्रन्थेष्वपि तत्र तंत्रयुक्तीनां प्रयोगः अस्ति। किंच तंत्रशास्त्रे अपि तंत्रयुक्तीनां प्रयोगः इति इंटरडिसिप्लिनरी मल्टीडिसिप्लिनरी मेथडालजी, कॉमन मेथडालजी, सर्वसाधारण पद्धतिः, शास्त्ररचन पद्धतिः, न केवलम् एकशास्त्रनिष्ठा, सर्वशास्त्रकारैः अपि उपादेया, पूर्वं स्वीकृता अपि इति अयम् इतिहासः प्रदर्शयति। एतेषु संस्कृतग्रन्थेषु तंत्रयुक्तीनां त्रिविधः प्रयोगः अस्माभिः द्रष्टुं शक्यः। एकः तावत् सम्पूर्णा सूची तंत्रयुक्तीनां समग्राणां सर्वासां तंत्रयुक्तीनाम् उल्लेखः, तेषां लक्षणं, परिभाषा,
कुत्र तस्मिन् ग्रन्थे प्रयोगः अपि कृतः अस्ति इति सन्दर्भप्रदर्शनम्। इयं सम्पूर्णा सूची समग्रोपयोगः तन्त्रयुक्तीनाम् इति कौटिल्यार्थशास्त्रे चरकसंहितायां सुश्रुतसंहितायां च तद्व्याख्यानसहकृततया इयं सम्पूर्णसमग्रोपयोगः इति प्रथमः प्रकारः। संक्षिप्ता सूची इति युक्तिदीपिका इति ग्रन्थः तत्र 12 तन्त्रयुक्तयः एव स्वीकृताः। 32 वा 36 वा यदा तन्त्रयुक्तयः तत्र अपेक्षितानां स्वग्रन्थे अपेक्षितानां 12 तन्त्रयुक्तीनां संक्षिप्तः उपयोगः अपि दृश्यते। तन्त्रयुक्तीनां संक्षिप्ता सूची द्वितीयः प्रकारः। केवलम् एकस्य द्वित्राणां वा तन्त्रयुक्तीनां स्वकार्यसाधकानां प्रयोगः उपयोगः अपि शास्त्रकारैः कृतः दृश्यते। एवञ्च उदाहरणार्थं शाङ्करभाष्ये ब्रह्मसूत्रभाष्ये एका एव अनुमतम् इति तन्त्रयुक्तिः उपयुक्ता। वामकेश्वरी मतविवरणम् ईश्वरप्रत्यभिज्ञा विवृतिविमर्शिनी इत्यादिषु तन्त्रशास्त्रग्रन्थेषु तावत् द्वित्राः युक्तयः प्रयुक्ताः। अनागतावेक्षणम् अतीतावेक्षणं तथा च अनुमततन्त्रयुक्ति इत्येवम् अपेक्षिताः द्वित्राः युक्तयः एव उपयुक्ताः। एवञ्च एवं त्रिधा अपि उपयोगः कृतः अधुना अपि कर्तुं शक्यते इति ज्ञातुं शक्यते। समग्रा तन्त्रयुक्तिः रिसर्च् पद्धतिरूपेण मेथडालजी रूपेण उपयोक्तुं शक्यते। स्वग्रन्थार्थं याः अपेक्षिताः युक्तयः ताः एव सङ्कलयितुमपि शक्याः। द्वितीयप्रकारः, कश्चन विषयः प्रसङ्गः उत्पन्नः यत्र तत् साधनार्थम् एकां वा द्वित्राणां वा पञ्चषाणां वा युक्तिमहम् उपयुञ्जे इत्यपि तत्र तन्त्रयुक्तीनां त्रिप्रकारकतया विधानत्रयेण अस्माभिः तस्य उपयोगः यः पूर्वं कृतः तस्य अनुसरणम् अधुना अपि कर्तुं शक्यते इत्येवम् अस्माभिः द्रष्टुं शक्यते। किञ्च यथा संस्कृतग्रन्थेषु तन्त्रयुक्तीनां प्रयोगः कृतः एवं प्राचीनतमिळ्ग्रन्थेष्वपि तन्त्रयुक्तीनां प्रयोगः उपलक्ष्यते। प्राचीनकालादपि तोल्काप्पियं, याप्पेरुङ्गलक्कारिगै, नन्नूल्, मारनलङ्कारम्, इलक्कणविळक्कं, स्वामिनाथम् इत्यादयः ये ग्रन्थाः सन्ति तत्रापि 32 तन्त्रयुक्तयः सन्ति। यथा संस्कृतग्रन्थेषु तन्त्रयुक्त्या सह तन्त्रगुणाः तन्त्रदोषाः च सन्ति, एवं तत्रापि तमिळ्ग्रन्थेष्वपि एते सर्वेपि अंशाः दृश्यन्ते, समानतया दृश्यन्ते। तत्रापि तमिळ् व्याकरणग्रन्थेषु, तत्र छन्दश्शास्त्रग्रन्थेषु, अलङ्कारग्रन्थेषु च तमिळ् साहित्ये तन्त्रयुक्तीनाम् उत्ति इति पदवाच्यानां युक्ति इति यत् संस्कृतभाषायाम् उच्यते तस्यैव तमिळ् भाषायाम् उत्ति इति उच्चारणं तस्य भवति। समानतया तन्त्रयुक्तीनाम् अत्यन्तं प्राचीने संस्कृतसमाने तमिळ् साहित्येपि प्रयोगः दृश्यते। ए.के. वार्ड्नर् इत्ययं महाभागः, यः इण्डियन् बुद्धिसम् भारतीयबौद्धधर्मः इति विषये स्वस्य शोधग्रन्थे सः कथयति, पालीसम्प्रदाये अपि यत्र नैके बौद्धग्रन्थाः, यस्यां भाषायां विशिष्टाः नैके बौद्धग्रन्थाः रचिताः, तेष्वपि ग्रन्थेषु पालीग्रन्थेषु तन्त्रयुक्तिप्रेरिताः शोध अभिव्यक्तिपद्धतयः, नेतिपकरणं, पेटकोपदेशः इत्यादयः दृश्यन्ते। तेषामपि प्रेरणामूलं तन्त्रयुक्तिः एव इति एवम् अस्माभिः द्रष्टुं शक्यते। एवञ्च प्राचीनसंस्कृतभाषा, तमिळ्भाषा तथा च पालीभाषा
इत्येवं प्राचीन भारतीय ज्ञान परंपरागत मुख्य ग्रंथानां न केवलं संस्कृतगतानां अपितु अत्यन्तं प्राचीन साहित्य संपदः निर्माणे अभिव्यञ्जने च तंत्रयुक्तीनां महद्योगदानम् आसीत् इति स्पष्टमेव अभिव्यज्यते। तमिळ् तंत्रयुक्तीनां संस्कृत तंत्रयुक्तीनां 20 संख्याकानां साम्यमपि अस्माभिः द्रष्टुं शक्यते इति। एवम् अस्मिन् व्याख्याने तावत् अस्माभिः तंत्रयुक्तीनां परिचयस्य द्वित्राः अंशाः गृहीताः। तन्नाम तंत्रयुक्तिशब्दस्य व्युत्पत्तिः, विदुषां मुखात् प्राचीनानाम् अर्वाचीनानां च मुखात् तंत्रयुक्तिविषये परिचयवचनं, तंत्रयुक्तेः परिभाषा, तस्य उपयोगस्य इतिहासः संस्कृतसाहित्ये, तमिळ्साहित्ये, पालीसाहित्ये च तस्य उपयोगस्य प्रयोगस्य च इतिहासः अस्माभिः दृष्टः। अग्रिमे व्याख्याने तावत् तंत्रयुक्तेः के अवयवाः सन्ति इति दृश्यन्ते। अनन्तरञ्च शास्त्रेषु तंत्रयुक्तीनां प्रयोजनानि कानि परिगणितानि वर्तन्ते इति वयं यदि पश्यामः तर्हि तंत्रयुक्तीनां परिचयः इत्ययं प्रविभागः, द्वितीयः प्रविभागः तेन परिपूर्णः भविष्यति।